अथ 23 सर्गः। इत्युक्त्वा मैथिलीम् राजा रावणः शत्रुरावणः सन्दिश्यत ततः सर्वा राक्षसीर्निर्जगामः। निष्क्रान्ते राक्षसेन्द्रे तु पुनरन्तः पुरम् गते राक्षस्यो भीमरूपास्ताः सीताम् समभिदुद्रुवुः। ततः सीतामुपागम्य राक्षस्यः क्रोधमूर्च्छिताः परम् परुषया वाचा वैदेहीमिदमब्रुवन्। पौलस्त्यस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्या त्वम् सीतेन बहुमन्यसे। ततस्त्वेकजटा नाम राक्षसी वाक्यमब्रवीत् आमन्त्र्य क्रोधताम् राक्षी सीताम् करतलोदरीम्। प्रजापतीनाम् षण्णाम् तु चतुर्थोऽयम् प्रजापतिः मानसो ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः। पुलस्त्यस्य तु तेजस्वी महर्षिर्मानसः सुतः नाम्ना स विश्रवा नाम प्रजापतिसमप्रभः। तस्य पुत्रो विशालाक्षि रावणः शत्रुरावणः। तस्य त्वम् राक्षसेन्द्रस्य भार्या भवितुमर्हसि। मयोक्तम् चारु सर्वाङ्गि वाक्यम् किम् नानुमन्यसे। ततो हरिजटा नाम राक्षसी वाक्यमब्रवीत् विवृत्य नयने कोपान्मार्जारसदृशे क्षणा। येन देवास्त्रयस्त्रिंशद्देवराजश्च निर्जितः तस्य त्वम् राक्षसेन्द्रस्य भार्या भवितुमर्हसि। वीर्योत्सिक्तस्य शूरस्य सङ्ग्रामेष्वनिवर्तिनः बलिनो वीर्ययुक्तस्य भार्या त्वम् किम् न लिप्ससे। प्रियाम् बहुमताम् भार्याम् त्यक्त्वा राजा महाबलः सर्वासाम् च महाभागाम् त्वामुपैष्यति रावणः। समृद्धम् स्त्रीसहस्रेण नानारत्नोपशोभितम् अन्तःपुरम् तदुत्सृज्य त्वामुपैष्यति रावणः। अन्या तु विकटा नाम राक्षसी वाक्यमब्रवीत् असकृद्भीमवीर्येण नागा गन्धर्वदानवाः निर्जिताः समरे येन सते पार्श्वमुपागतः। तस्य सर्वसमृद्धस्य रावणस्य महात्मनः किमर्थम् राक्षसेन्द्रस्य भार्या त्वम् नेच्छसे दमे। ततस्ताम् दुर्मुखी नाम राक्षसी वाक्यमब्रवीत् यस्य सूर्यो न तपति भीतो यस्य समारुतः न वाति स्मायतापाङ्गि किम् त्वम् तस्य न तिष्ठसे। पुष्पवृष्टिम् च तरवो मुमुचुर्यस्य वैभयात् शैलाः शुश्रुवः पानीयम् जलदाश्च यदेच्छति तस्य नैरृतराजस्य राजराजस्य भामिनी। किम् त्वम् न कुरुषे बुद्धिम् भार्यार्थे रावणस्य हि। साधु ते तत्त्वतो देवि कथितम् साधु भामिनी ग्रहाण सुस्मिते वाक्यमन्यथा न भविष्यसि। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 23 सर्गः।